ମୁଁ ମାନିନେଲି ତୁ କୁଳଶ୍ରେଷ୍ଠ ବ୍ରାହ୍ମଣ। ହେ, କଣ ଅଛି ତୋ ଘରେ? ପ୍ରମାଣ ଦେଲୁ, ଦେ ପ୍ରମାଣ। ॐ अखण्डमण्डलाकारम् व्याप्ततेनं चराचरम् तत्पदं दर्शितं जैनं तस्मै श्री गुरवे नमः। ॐ शुक्लाम्बरं धरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्यं नरे चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तिपौत्रमकलशं पराशरात्मज वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय वैष्णवे नमो वै ब्रह्मविधये वसिष्ठाय नमो नमः।